कोलम् निज बीज सन्ततिरयस्कान्तो फलम् सूचिका साध्वीनैज विभुम् लताक्षितिरुहम् सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा भक्तिरुच्य आनंदशुभिरातनोतिलकम नैमल्यतनम वाचा शंख मुखे स्थितैश्चरा पूर्ति चरमृत रुद्राक्षन देव वपुषो रक्षाबवना पर्यके विवेश्य भक्त

नव्योपहारायते व्योपहारायते भक्तिम् किम् न करोत्यहो वनचरो भक्तावतम् सायते वक्षस्ताडनमन्तकस्य कठिना भूभृत् पर्यटनम् न मत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किम् वोचितम् मच्चेतो मणिपादुका शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीजलरत्दीपकलिका नीराजन कृष्ट् मुक्तिवधू स्तनो दिवृताश्लेशवा पते ये तस्थव पाद पद भजनम तेह किं दुर्लभम